या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम्। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम्। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम्। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम्। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम्। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम्। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम्। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम्। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम्। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम्। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम्। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता
संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं
सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव
सिन्दूरं प्रतिगृह्यताम्। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता। सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनम्। शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम्। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता। सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनम्। शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम्। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता। सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनम्। शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम्। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता। सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनम्। शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम्। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता। सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनम्। शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम्। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता। सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनम्। शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम्। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता। सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनम्। शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम्। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता। सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनम्। शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम्। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता। सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनम्। शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम्। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता। सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनम्। शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम्। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता। सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनम्। शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम्। या देवी सर्वभूतेषु
मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं
सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम्। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम्। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम्। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम्। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम्। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम्। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम्। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम्। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम्। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम्। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम्। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं
संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनम् शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनम् शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनम् शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनम् शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनम् शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनम् शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनम् शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनम् शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनम् शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनम् शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनम् शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं
सौभाग्यं सुखवर्धनम् शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनम् शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनम् शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनम् शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनम् शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनम् शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनम् शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनम् शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनम् शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनम् शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनम् शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनम् शुभदं कामदं चैव
सिन्दूरं प्रतिगृह्यताम्। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनम् शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम्। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनम् शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम्। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनम् शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम्। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनम् शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम्। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनम् शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम्। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनम् शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम्। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनम् शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम्। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनम् शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम्। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनम् शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम्। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनम् शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम्। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनम् शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम्। या देवी सर्वभूतेषु
मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव